Hare Krishna, my name is Sanvi Sushil Karad. Class name 3rd Nilgiri, class 3rd B, school name Delhi World Public School. Today I am telling you 10th Gita from Bhagavad Gita 30 श्लोक्स. अथ दशमो अध्यायः. श्रीभगवानुवाच भूय एव महाभावो शृणु मे परमावचः यत्तेह प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुषुर्गणाः प्रभवं नाम ऋषयः अहमादिधि देवानां महर्षीणां च सर्वशः यो मामजमनादिञ्च वेत्ति लोकं महेश्वरम् असम्मूढसमर्थेषु सर्वपापे प्रमुच्यते बुद्धिर्ज्ञानसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च अभयम् एव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता एषा लोक इमाः प्रजाः एतां विभूतिं योगं च मम यो इति तत्त्वतः सविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभुः मत्तः सर्वप्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतं प्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषामेव अनुकम्पार्थमहं ज्ञानजं तमः नास्यात्मात्मभावस्थो ज्ञानदीपेन भास्वता. अर्जुनवाच परं ब्रह्म परं धाम पवित्रं परं भवान् पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम् अहोस्त्रांश्य सर्वे देवर्षि नारदस्तथा असितो देवलो व्यासः स्वयं चैव प्रविष्मे सर्वमेतत् तन्मन्य यन्मा वदसि केशव न हि ते भक्तुं वित्तिं विदुर्देवानुदानवाः स्वयमेव नात्मनात्मानं वेत्तत्वपुरुषोत्तम भूतभावान् भूतेश देवदेव जगत्पते वक्तुम् अहर्षशेषेण दिव्या हि आत्मविभूतयः प्राधान्यतः कुरुश्रेष्ठ नास्त्यन्तो निस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताश्रये स्थितः अहमादिश्च मध्यञ्च भूतानाम् अन्त एव च आदित्यानाम् अहं विष्णु ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणाम् अहं शशि वेदानां सामवेदोऽस्मि देवानाम् अस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषु रक्षसा वसुना पावकश्चास्मि मेरुः शिखराणाम् अहं पूर्वदशाच्च मुख्यं वा विद्धि पार्थ बृहस्पतिं सेनानीनाम् अहं स्कन्दः सरसामस्मि सागरः महर्षिणा भृगुरहं गिरामस्म्येकमक्षरम् यज्ञानां जपेऽग्निस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षिणा च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां विधिम् अमृतोद्भवम् एतावतं गजेन्द्राणां नराणां च नार्धूपम् आयुधानाम् अहं रविरं धेनूनामस्मि कामधुः प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वर्णो यादसामहं पितॄणां मह्यमाच्चास्मि यमः सेताम् अहं प्रेणादयश्चास्मि दैत्यानां कालः कलयताम् अहं मृगाणां च मृगेन्द्रोऽहं वैनते च पक्षिणां हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. थँक्यू.